तानो मनुदेशमो अद्यन्दुहानाः देनव्यागत्वान् रूपदृष्टिभेदो अयं मुहूर्तस्तु मुहूर्तो अस्तु गोविन्दाय नमः विष्णु विष्णुर्मधोस्तु धात्री प्रमावामना श्रीधरा विशेषेहरावद्धनाभा दामोदराय नमः संकर्षणा वासुदेवा प्रद्युम्ना दर्शितु अनिरुद्धा पुरुषोत्तम अगोक्षर्या नारसिंहादुता जनार्दन उपेन्द्र हरे श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः ओम गोविंद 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 उत्तिष्ठन्तु भूतविधाताः एते भूभारकाः एतेषां मनोविनो ब्रह्म कर्म समारभे ओम भूः ओम महः ओम जनः ओम तपः ओम सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियायो न प्रचोदयात् उमा पूज्योतिर्गमतं ब्रह्मादो वस्तुवरोम मम अनुकूलिपात्ता दुर्गक्षेकारक परमेश्वर विद्या परमेश्वर प्रेक्षधर्म सुभाभ्याम शुभे स्वामूर्ते श्री महावर्तमानस्य आद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलिगे ब्रह्मपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिण दिग्भागे ईशान्यप्रदेशे सिंहाचलक्षेत्रसमीपे सर्वरूपेभ्यो नमः ये गणानां तत्संगत्वेन कलशावाहनं कुर्यात् कलशे गन्धपुष्पाक्षतान् दर्शयश्च कलशस्य मुखे विष्णु कण्ठे रुद्रसमापिता मूले तत्र स्तोत्रममध्ये मात्नासुतः कुक्षौ सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अङ्गैस्तैता सर्वे कलशां दिवि समास्थिताः देवमात्मानं पूजाद्रव्येनैव सम्प्रोक्ष्य अपवित्र पवित्रो वा सर्वाभक्ताङ्गतो वा यस्मरे देहि भोग्यं ज्योत्पत्तेमुसरतु मर्यन्दते अमृतं वैताः अमृतमापः प्राणानेव तद्वीर्या स्थिरो भव भरतो भव सुमुखो भव पुत्रधर्मो भव स्थिरासनं कुरु गणपति देवताभ्यो नमः ध्यानं समर्पयामि गणानां त्वा गणपतिं हवामहे कविं कवीनात्मस्तवस्तौ ध्यात्यादिं ब्रह्मणां ब्रह्मणसुधा आनन्दसुन्वन्नोति व्यक्तिगतसाधनं गणपति देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि नीरु जलन्ति आपो ईशाम योगवस्थान विद्ये घातना महीजनाय गच्छति यो वस्त्रतभोक्तः तस्य बाध्यतेहनः विदधीरव मातरः तस्मा अरङ्गमामुः यशिक्षयाय विद्वापो स्नेहातनः श्रीमहागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि अद्भुतादर्शनामृषामि धेनोः दुर्गा पूयमानो अविद्युदावर्तरेणो हिरण्योभिस्मानो ऋणो देवतामः ओम गं गणपतये नमः भक्तयुग्मान्तरम् अक्षतां समर्पयामि यज्ञोपवीतर्पणे पूजयामि शुकाय नमः एकदन्ताय नमः कपिलाय नमः गजकन्निकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः पालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्भाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रचोदकाय नमः श्री महागणाधिपतये नमः षोडशनाम पूजां च समर्पयामि रूपं ओम दशाङ्गबुद्धिलोपेतं सुगन्धं च सुमनोहरं विलेपनं सुरं श्रेष्ठं कनकाभरणभूषितं भगवान् देवताभ्यो नमः श्री महागणाधिपतिदेवताभ्यो नमः इति धूपमाज्ञापयामि साक्षात् दीपं दर्शयामि ब्राह्मणोपसुमुखमासीत् बाहुराजयकृतः पूर्वोदयैर्वैद्यः अभ्यासं सूर्यो अदायता नागन्धे सहितम् आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां श्रीमहागणाधिपतये नमः धूपमाज्ञापयामि साक्षात् दीपं दर्शयामि नैवेद्यम् ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियायो न प्रचोदयात् तद्जन्मतेना परिहिंसयामि अमृतवस्तु अमृतोपस्तन्नवति श्रीमहागणाधिपतिदेवताभ्यो नमः कल्पोक्तप्रकारेण कदली प्रोवा नैवेद्यं समर्पयामि ओम प्रेणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि
ताम्बूलं समर्पयामि नाभ्यातीर्थरिक्षं श्रीविष्णो ज्योतम्बर्धितां तभ्यां भूमिर्दिधस्तोत्रातु तदा लोकाग्नकल्पयन् ताम्बूलं समर्पयामि नमस्करोमि नमस्कारान् समर्पयामि अनयाध्येन आचारपूजाति भगवान् सर्वात्मकः ओं गं गणपतये वरवरद सर्वजनमे वसमाने वसमानया एकदन्ताय विद्महे वक्रतुण्डाय धीमहि प्रचोदयात् कृतगं सत्यं परब्रह्म ऊर्ध्वरीतं विरूपाक्षं विश्वरूपाय गणपतिदेवतार्पणमस्तु सुमुखश्चैतनन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षापालपिण्डो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि पठेस्ति आलपि विद्यारम्भे वाहेता प्रवेशे निगमेतः सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायतः श्रीमहागणाधिपति देवतार्पणमस्तु गणपति देवता प्रसादं चिरसाधुनाभि सहस्रपरमादेवी शतमूलास्ताङ्कुलः सर्वविमरतु मे पापं दूर्वा विश्वप्रधानमन्त्री गणपति देवतार्पणमस्तु महागौरी देवताभ्यो नमः नमः भगवान् देवताभ्यो नमः नमः ओम जातरे निदेशनवामरातीयतोनितः तनपरुषै दुर्गानित्वा नादुवर्गोद्भवाय नमस्ते पद्ममुखे नमस्ते पद्मनाभप्रियाय नमस्ते रामाय नमस्ते पद्मगन्धिन्ये नमस्ते पुण्यगन्धाय नमस्ते सुप्रसन्नाय नमस्ते प्रह्लादमुखे नमस्ते कृष्णगन्धे नमस्ते शुक्लमाल्याम्बराय नमस्ते प्रिये नमस्ते भास्करे नमस्ते बिल्वलयाय नमस्ते वरारोहाय नमस्ते यशस्विन्ये नमस्ते दानान्यकर्मणे नमस्ते प्रेरणगौर्याय नमस्ते अनुग्रहप्रदाय नमस्ते ऐं ह्रीं श्रीं श्रीं श्री आभरणदेवी देवताभ्यो नमः महागौरी महादुर्गाम्बिका देवी देवताभ्यो नमः नानाविधपरिमलपत्रपुष्पाक्षते पूजयामि धूपं वनस्वच्छभवेदिकेर्नागन्धेर्नयेतम् आग्रे सर्वदेवानां दुर्गोऽयं दतिर्यतां द्वात्तेन पुराणाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः मरुभ्यत्यं नाभ्य आप्यन्तरिक्षं श्रीविष्णो द्वसंवर्धिताम् अभ्यां भूमिर्द्विषस्तोत्रात् तदा लोकान् कल्पयन् भोगे क्लेशकर्पूरेणागबलेन मुक्ताचूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यताम् श्री आभरणदेवताभ्यो नमः ताम्बूलं समर्पयामि कर्णाभरणदेवताभ्यो नमः वेदाहमेति नीराजनम् ओम वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमस्तु भारे सर्वाणि रूपाणि वीक्षते यः नामानि कृत्वा अवर्णयधास्ते साम्राज्यं भोज्यं स्वराज्यं वैराज्यं भारते स्थितं पर्यापयायनन्तराय सर्वस्तोमोऽतुरात्त उत्तमो महद्भवति सर्वस्यापि सर्वमेव तेन आप्नोति सर्वं धियति अग्निर्हसमुपधारितम् ऐन्द्राग्नुपधारितम् नमो नमो भवति जायमानो महनं केतुर्षामे चक्रे भागं देवेभ्यो वेदात्रिदायमात्रदिगेभ्यो निमङ्गलानि भवन्तु समस्तश्रीरस्तु कलकलुकोण्डि समस्तसन्मङ्गलानि भवन्तो ब्रुवन्तु ओम जातवेदिवामस्वामराति यतो नितहाति वेदः सरपदे दुर्गाणि विश्वा नायेव सिन्धुं दुरिताब्जग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोदरीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये हितरहितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् सस्यविरति दुर्गाणि विश्वाः पूश्च पृथ्वी बहुलावुर्वे भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदसिन्धुं ननवादुरिताधिवर्षि अग्ने अत्रिवन्मनसाद्नुनानो अस्माकं भोज्यविता तनूनां प्रोतानादितगुं सावानमुग्रमग्निगुंहुवेम परमस्तदस्तातो तमः परुषै दुर्गानि विश्वा शामद्देवोद्विताद्यग्निः रत्नोषकमेघ्व अध्वरेसुनाश्च होता नव्यच्छतक्षे स्वाञ्चा आग्ने तनुवंशप्रियं कास्मभ्यं च सौभगमायजस्व गोभिर्दृष्टमयजो निषिक्तं तमेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोकैः मादयन्तां
ఓం కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గి ప్రచోదయాత్. కృతజ్ఞం సత్యం పరబ్రహ్మ పురుషం కృష్ణపింగరం ఊర్ధ్వరీతం విరూపాక్షం విశ్వరూపాయ వై నమో నమః. శ్రీ ఆభరణ దేవతాభ్యో నమః. ఆవాహనాది షోడశోపచార పూజాచి భగవాన్ సర్వాదేవ ప్రసాదమితిరతా గృహ్ణామి సహస్రమూలాంకురాత్. ఆభరణ దేవతా ప్రసాద సిద్ధిరస్తు. వర్గస్వచ్ఛు భగవాన్ దేవతాభ్యో నమః. ఆభరణ దేవతా ప్రసాదం శిరసా గృహ్ణామి సహస్రపరమాదేవి శతమూలాంకురః. సర్వన్మరతు మే పాపం ధూర్వా దుఃఖప్రణాశని. పల్లంతో పైకమైన దేవాః తాని ధర్మాణి ప్రథమాన్యాసం దేహనాథం మహిమానుకుంటే యత్ర పూర్వే సాధ్యాస్తంతి దేవాః యథాస్థానం ఉద్వాసయామి. ఆభరణ దేవత గణపతి దేవత యథాస్థానం ఉద్వాసయామి. శోభనకాలే పునరాగమనాయ చ శ్రీలక్ష్మీనారాయణ ఉమామహేశ్వర స్వామి పరబ్రహ్మార్పణమస్తు. ఆభరణ దేవతార్పణమస్తి భవంతో బ్రువంతు. ప్రసాదం శిరసా గృహ్ణామి సహస్రపరమాదేవి శతమూలాంకురః గచ్చేది. సర్వం హరతు మే పాపం దూర్వా దుఃఖప్రణాశని. నాని అదే అందుకే నేను కింద పెట్టాను. పక్కకే ఉండాలట. ఇలా తగడాలి కదా, ఎక్కువ వచ్చింది అంటే వెడల్పు ఎక్కువ వస్తుందేమో. ఏది ఇలా చూస్తానండి. వెడల్పు ఎక్కువ వస్తుంది. బాబు నేను వెళ్ళిపోతాను దూరంగా. మాకు జాగ్రత్త బాబు. బాబు జాగ్రత్త. మా చూపుకి అసలు నొప్పి పెట్టకూడదు. మీరు ఏం చేస్తారు మనకు తెలియదు. అసలు నొప్పి పెట్టకూడదు. సరిపోయిందా? ఓకే ఏం లేదమ్మా. ఈ రాజు దగ్గరిస్తే బాధపడితే చెప్పి పుట్టికెళ్ళరా. అయిపోయిందిరా, అయిపోయింది. అదేంటి బాబా కావాలా? బాబా బాబా నా పాపేరా అన్న
ఎవరిది అన్నారు నాని